सानाच्युतादौ शिरसि विनिहता मन्दपादारविन्दैराप्तैव गिन्द्रामुखी प्रतिपदमनिसा चिन्ततां चिन्तरूपा संसारे सारभूता त्रिभुवनजननी शीर्णमस्ता प्रशस्ता मिष्टान्तामिष्टदात्री कलिकलुसहरा चेतसा चिन्तयामि मचेतसा चिन्तयामि।